ॐ नमः शिवय श्रीशात्मभूमख्यसुरार्चिताङ्ग्रीं श्रीकण्ठशैर्वादिपदाभिधेयं श्रीशङ्कराचार्यहृदब्जवासं श्रीचन्द्रमौलीशमहं नमामि चण्डांशुशीतां शुक्रुशानुनेत्रम् चण्डीशमुख्यप्रमदेढ्यपादं षडस्य नागस्य शुशोऽपि पार्श्वम् श्रीचन्द्रमौलीशमहं नमामि द्रव्यादिसृष्टिस्थितिनाशहेतुं रव्यादितेजांस्यपि वासयन्तं पव्यायुधादिस्तुतवैभवं तम् श्रीचन्द्रमौलीशमहं नमामि मौलिस्फुरजह्नुसुतासितांशुं व्यालेशसंवेष्टितपाणिपादं शूलादिनानयुदशोभमानं श्रीचन्द्रमौलीशमहं नमामि लीलाविनुद्भुतकृतां तदर्पम् शैलात्मजा संश्रितवामभाघं शूलग्रनिर्भिन्नसुरारिसङ्गं श्रीचन्द्रमौलीशमहं नमामि सते परिगीयमानम् परिगीयमानं यतेर्मुनीन्द्रैपरिसेव्यमानं न ते सुरेन्द्रैरविपूज्यमानम् श्रीचन्द्रमौलीशमहं नमामि मतैभकृत्य परिशोभिताङ्गं चित्ते यतीनां सततं वसन्तं विद्देशमुख्यै परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चित्यमानम् संसारपातो निधिकर्णधारं तं सामगानप्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमहं नमामि नतागहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपं हतादकं हृद्यपराक्रमं तम् श्रीचन्द्रमौलीशमहं नमामि मायातिगं वीतभयं विनिद्रं तकं मृत्युहरं महेशं फालानलं नीलगलं कृपालुं श्रीचन्द्रमौलीशमहं नमामि मित्रं हि यस्या पुत्रश्च विघ्नोघविभेददक्षः पात्रं कृपायश्च समस्तलोकः श्रीचन्द्रमौलीशमहं नमामि इति श्रीचन्द्रमौळीश्वरवर्णमालास्तोत्रं सम्पूर्णम्